वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दातिथियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोऽध्यायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं दैले वेश्यति सर्वं जगदिदं दैप्रद्येति त्वं भूमिरापो नलो निलो नभः त्वं तद्वारि वाग्परिपिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारेशितोष नित्यं त्वं शक्तित्रयात्मः त्वं योगिनो ध्यायेन नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं ज्योतिस्त्वं चन्द्रमास्त्वं ब्रह्मभोर्भवस्वरभवम् गणादि पूर्वमुच्चारे वर्णादेः स्तुतनन्धरम् अनस्वारपरदरः अर्धेन्दलिशितं तदा धारेण वृत्तम् एतत्त्वमनस्वरूपं तगाररूपं गारो मध्यवरूपम् अनस्वारसान्त्यरूपम् इन्दुरुद्ररूपम् आदसन्धानं सगंगिता सन्धिः श्रीशैषा गणेश विद्याः तनः ऋषिः निचोट्गायत्री छन्दः ओम श्री महागणपतिर्देवता ओम गं गणपतये नमः एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं तदरस्तं भाषमङ्कुशधारिणं रतं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं श्वेतवर्णः रक्तवाससो रक्तगन्धानिलिब्धाङ्गं रक्तपुष्पैषितपूजितं भक्तानगम्बिनं देवं जगत्कारणमक्षुतम् आविर्भवदन्तर्ठयादो प्रकृतेः पुरुषात्परम् एवं यादितियो नित्यं स योगी योगिनां वरः नमो भ्राजपतये नमो गणपतये नमः प्रपदपतये नमस्ते अस्तु लम्बोदराय ईशकदण्डाय विघ्नविनाशिने शिवसुधाय ॐ श्रीवरदमूर्तये नमो नमः एतद्धर्मशीर्षं योदीते सब्रह्मभूयाय कल्पते सर्वत्र सुगमेतते सर्वविघ्नैर्नबाध्यते सवज्जमहापादको बाधकाः प्रमुक्षते सायमदीयानो दिवसकृतपापं नाशयति प्राधरदीयानो रात्रिकृतपापं नाशयति सायप्राधप्रयञ्चानो साक्षोभापो भवति धर्मार्थकामि मोक्षं च विन्दति इदमधर्मशीर्षमसस्याय न देयं यो यदि मोहाद्धास्यति स पापीयान् भवति सहस्राः वर्धनात् यं यं खाममदीते तं तमनेन साधयेत् अनेन गणपति